सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सहजननी सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सहजननी सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सहजननी सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सहजननी सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सहजननी सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सहजननी सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां
सह जननी संचिन्तयति यः सकर्ता काव्यानां भवति महतां भंगिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सह जननी संचिन्तयति यः सकर्ता काव्यानां भवति महतां भंगिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सह जननी संचिन्तयति यः सकर्ता काव्यानां भवति महतां भंगिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सह जननी संचिन्तयति यः सकर्ता काव्यानां भवति महतां भंगिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सह जननी संचिन्तयति यः सकर्ता काव्यानां भवति महतां भंगिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सह जननी संचिन्तयति यः सकर्ता काव्यानां भवति महतां भंगिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सह जननी संचिन्तयति यः सकर्ता काव्यानां भवति महतां भंगिरुचिभिः
वचोभिर्वाग्देवीं वदनकमलामोदमधुरहि। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सहजननि सञ्चिन्तयति यः। सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवीं वदनकमलामोदमधुरैः। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सहजननि सञ्चिन्तयति यः। सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवीं वदनकमलामोदमधुरैः। सावित्रीभिर्वाचां शशिमनिशीलाभङ्गरुचिभिः वशिन्यादिभिस्त्वां सहजननि सञ्चिन्तयति यः। सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवीं वदनकमलामोदमधुरैः।